अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। एकादशवर्गस्य दर्शनं 1 इति पाठ्यग्रन्थस्य पञ्चमः पाठः तर्कसंग्रहे पदार्थविवेचनम् इति तस्य द्वितीयो वर्गः। क्रमप्राप्तः षष्ठो वर्गः। पदार्थपरिचयानन्तरं तत्र पदार्थानां मध्ये द्रव्यस्य परिचयं कारयित्वा इदानीं द्वितीयस्य पदार्थस्य गुणस्य परिचयं प्रयच्छति। मूलग्रन्थः रूपरसगन्धस्पर्शसङ्ख्यापरिमाणपृथक्त्वसंयोगविभागपरत्वापरत्वगुरुत्वद्रवत्वस्नेहशब्दबुद्धिसुखदुःखेच्छाद्वेषप्रयत्नधर्माधर्मसंस्काराश्च तत्त्वं तत्र धर्माधर्मसंस्काराः इत्येतावत्पर्यन्तं समस्तम् एकं पदम्। तदानीं तस्य विग्रहः रूपञ्च रसश्च गन्धश्च स्पर्शश्च संख्या च परिमाणञ्च पृथक्त्वञ्च संयोगश्च विभागश्च परत्वञ्च अपरत्वञ्च गुरुत्वञ्च द्रवत्वञ्च स्नेहश्च शब्दश्च बुद्धिश्च सुखञ्च दुःखञ्च इच्छा च द्वेषश्च प्रयत्नञ्च धर्मश्च अधर्मश्च संस्कारश्च इति धर्माधर्मसंस्काराः इति समस्तं पदं भवति। चकारबहुलः द्वन्द्वः पूर्ववदेव द्वन्द्वसमासः। संस्काराश्च इत्यस्ति चकारः अनन्तरं चतुर्विंशतिर्गुणाः। संस्काराः चतुर्विंशतिर्गुणाः तावदेव अस्ति, चकारोपि नास्ति। अत्र चतुर्विंशतिः इत्येवं रूपेण संख्यावाचकः शब्दः। तेन किं भवति? न्यूनाधिकसंख्या व्यवच्छेदः भवति। नाम गुणाः चतुर्विंशतिः एव, त्रयोविंशतिः अपि न, पञ्चविंशतिः अपि न, ततोप्यग्रे तु सर्वथा। अतः संख्यावाचकेन शब्देन तत् निवृत्तं भवति। वस्तुतः पूर्वम् एकं प्रोक्तं, पृथिव्यप्तेजो वायुवाकाश नवद्रव्याणि इत्युक्तं। तत्रापि नवेति पदेन नवैव इत्यत्र नव इति संख्यावाचकेन पदेन न्यून अधिकसंख्यायाः व्यवच्छेदो भवति इत्युक्तं। परन्तु न्यूनसंख्या न अधिकसंख्या न इत्युक्तं चेत् अधिकस्य अभावः इति चेत् दशमस्य अभावः, दशमो न इति। दशमाभावः इति वक्तव्यं चेत् दशमः सिद्धः भवेदेव खलु प्रतियोगिरूपेण इत्युक्तं। तदानीं किं समाधानं प्रोक्तं? द्रव्यत्वं पृथिवीत्वादि नव अन्यतमव्याप्यम् इति व्याप्तिलाभाय इत्युक्तं। नाम द्रव्यत्वं पृथिव्यादि नव अन्यतमव्याप्यम् इति व्याप्तिलाभाय। यत्र यत्र द्रव्यत्वं तत्र तत्र पृथिव्यादि नव अन्यतमम् उक्तं खलु। एवमेव अत्र किं वक्तव्यं भवति? चतुर्विंशतिः इत्युक्तं न्यूनाधिकसंख्याव्यवच्छेदाय इत्युच्यते, परन्तु पञ्चविंशतिः न इत्यनेन
पञ्चविंशतिः सिद्धा एव खलु भवति प्रतियोगिरूपेण इति आक्षेपः। तदर्थं किं प्रोक्तं, किं वक्तव्यमत्रापि गुणत्वं भवति चेत् गुणत्वं तत्र गुणत्वं कीदृश व्याप्तिः का तर्हि संख्यावादिकशब्देन केन किं सिद्धं भवति? रूपत्वं सिद्धं भवति। न न संख्यावाचिकशब्देन का व्याप्तिः सिद्धा भवति? गुणव्याप्तिः। न यत्र यत्र का व्याप्तिः? यत्र यत्र गुणत्वं तत्र तत्र रूपादि चतुर्विंशति अन्यतमम् इति व्याप्तिविलाभाय। नाम किं वक्तव्यं? तत्र तत्र यथा व्याप्तिलाभाय इत्युक्तं तद्वदेव अत्रापि व्याप्तिलाभाय एव संख्यावाचकः शब्दः। समझ में आया? गुणत्वं रूपादि रूपादि अन्यतमव्याप्यम् इति व्याप्तिलाभायैव अत्र चतुर्विंशतिः इत्याकारकसंख्यावाचकशब्दः, न तु न्यूनाधिकसंख्याव्यवच्छेदाय। एवञ्च प्रतियोगिरूपेण अधिकसंख्या सिद्धा एव भवति, अतः एतादृशं व्याप्तिलाभाय इति उक्तं खलु, तदत्रापि अन्वेतव्यम्। यत्र यत्र भवति सर्वत्रापि अग्रेपि उत्क्षेपणादि इति उच्यते चेत् तत्रापि एव। तर्हि गुणाः चतुर्विंशतिः इत्युच्यते। किं नाम गुणत्वं तद्वक्तव्यं खलु, अतः तद्दर्शयति यत्र द्रव्यकर्मभिन्नत्वे सति सामान्यवान् गुणः। सामान्यवत्वं केवलं पश्यतु, सामान्यवान्, सामान्यं नाम जातिः, द्रव्यं गुणः कर्म सामान्यं, समानानां भावः सामान्यं, द्रव्यत्वं गुणत्वं कर्मत्वम् इति भवति खलु। तत् कुत्र भवति? एतेषु त्रिष्वेव भवति। जातिः द्रव्यादित्रिकवृत्तिः, द्रव्ये गुणे कर्मणि च भवति। जातौ जातिर्नास्ति, सामान्ये सामान्यं नास्ति, ज्ञायते? गुणत्वे गुणत्वत्वं नास्ति, गुणे गुणत्वमस्ति। एवमेव विशेषादिषु जातिर्नास्ति, केवलं द्रव्ये गुणे कर्मणि च, ज्ञायते? द्रव्ये गुणे कर्म केवलं सामान्यवत्वम् इत्युच्यते। तर्हि सामान्यवत्वं गुणे द्रव्ये गुणे च आगच्छति, द्रव्ये कर्मणि च आगच्छति। अतः द्रव्यकर्म भिन्नत्वे सति सामान्यवत्वम् इत्युक्तम्। तत्र द्रव्यगुणत्वं वर्तते चेत्, सामान्यवत्वं वर्तते चेदपि द्रव्यकर्म भिन्नत्वं नास्ति। द्रव्ये द्रव्यत्वमेव अस्ति। एवं कर्मणि द्रव्यकर्म भिन्नत्वं नास्ति, कुतः? कर्मत्वं तत्र अस्ति। अतः द्रव्यकर्म भिन्नत्वे सति गुणत्वं सामान्यवत्वं कुत्र आगच्छति? गुणे एव आयाति। अतः द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः। द्रव्यकर्म भिन्नत्वे सति सामान्यवत्वं गुणस्य लक्षणम्। अथवा गुणत्वजातिमान् गुणः। गुणत्वजातिः कुत्र अस्ति? गुणे एव अस्ति। गुणत्वजातिः न द्रव्ये न कर्मणि। कर्मणि का जातिः? कर्मत्वजातिः। द्रव्ये द्रव्यत्वजातिः। गुणत्वजातिस्तु गुणे एव भवति, अतः गुणत्वजातिमान् गुणः। अतः एवञ्च लक्षणद्वयं सिद्धं। द्रव्यकर्मभिन्नत्वे सति सामान्यवत्वं गुणस्य लक्षणम्, अथवा गुणत्वजातिमत्वं गुणस्य लक्षणम् इति सिद्धं भवति। तदग्रे कर्म उत्क्षेपणापक्षेपणाकुञ्चन प्रसारणगमनानि पञ्चकर्माणि। अत्रापि एवमेव उत्क्षेपणञ्च अपक्षेपणञ्च आकुञ्चनं च प्रसारणं च गमनं च उत्क्षेपणापक्षेपणाकुञ्चन प्रसारणगमनानि पञ्चकर्माणि। पञ्च इति संख्यावाचकशब्दः। अत्रापि न्यूनाधिकसंख्याव्यवच्छेदाय। एवञ्च अधिकं प्रतियोगिरूपेण सिद्धं भवति। अतः किं वक्तव्यं? कर्मत्वम् उत्क्षेपणादि पञ्चान्यतमव्याप्यम्। उत्क्षेपणादि अन्यतमव्याप्यम्। यत्र यत्र कर्मत्वं तत्र तत्र उत्क्षेपणादि अन्यतमम्
अन्यतमत्वम् इति वक्तुं शक्यते। तादृशव्याप्तिलाभाय अत्र पञ्च इति संख्यावाचकः शब्दः। अत्र पुनः कर्मणः लक्षणं नोक्तं, साक्षात् कर्माणि पञ्च इत्युच्यते। तर्हि किं नाम कर्म? यथा किं नाम गुणः तस्यापि लक्षणं प्रोक्तं, तद् किं नाम कर्म इति चेत् तदानीं तस्य लक्षणमपि वक्तव्यं भवति। लक्षणं कस्य उच्यते? कर्मणः उच्यते। यस्य लक्षणं तद् लक्ष्यं, यत् यः धर्मः उच्यते तत् लक्षणं। लक्षणं नाम असाधारणधर्मः। असाधारणधर्मः इति चेत् कोऽर्थः? अन्यस्मिन् न भवति, केवलं तस्मिन्नेव भवति। साधारणधर्मः इति चेत् सर्वेषु भवन्ति, असाधारणः इति चेत् तस्मिन्नेव विद्यमानः धर्मः। अतः लक्षणं नाम असाधारणो धर्मः। यस्य असाधारणधर्मः तत् लक्ष्यम्। इदानीं द्रव्यलक्षणं प्रोक्तं। किमिति? कर्म इति लक्ष्यं। द्रव्यलक्षणं किं प्रोक्तं? द्रव्यत्वं द्रव्यलक्षणम्। और द्रव्यत्व जातिमत्वं द्रव्यसामान्यलक्षणम्। और गुणवत्वं गुणवत्वं द्रव्यादिकर्म भिन्न सामान्यवान् गुणः। गुणस्य लक्षणं तत् द्रव्यस्यैव अपरं लक्षणं पूर्वस्मिन् पाठे आगतं खलु। गुणत्वं समवायिकारणत्वं गुणत्ववत्वं गुणत्ववान् गुणत्ववत्वं द्रव्यस्य लक्षणम् एवं द्रव्यत्वं गुणस्य लक्षणं समवायिकारणत्वं द्रव्यस्य लक्षणं। कारणानि भवन्ति, तत्र समवायिकारणं द्रव्यमेव भवति इत्युक्तं खलु। अतः तदपि लक्षणं। तत्र लक्ष्यं किं? द्रव्यं। लक्षणं किं? गुणत्वम् अथवा द्रव्यत्वम् अथवा समवायिकारणत्वम् इति लक्षणत्रयं प्रोक्तं। नाम असाधारणधर्मत्रयं प्रोक्तं। कस्य? द्रव्यस्य। एवं गुणस्य लक्षणं किं प्रोक्तं? सामान्यवत्वं गुणस्य लक्षणं। सामान्यवत्वं वा गुणत्वजातिमत्वं। गुणत्वजातिमत्वं वा सामान्यं। द्रव्यकर्म भिन्नत्वे सति गुणत्वं द्रव्यस्य गुणस्य सामान्यलक्षणम् अथवा गुणत्वजातिमत्वं सामान्यलक्षणं। तदानीं लक्ष्यं किं तत्र? गुणः लक्ष्यम्। असाधारणधर्मः द्रव्यकर्म भिन्नत्वे सति गुणत्वम् अथवा गुणत्वं गुणत्वजातिमत्वम् इति लक्षणम् असाधारणधर्मः। एवमेव अत्रापि कस्य लक्षणमुच्यते? कर्मणः लक्षणमुच्यते। कर्मणः लक्षणमुच्यते चेत् लक्ष्यं किं? कर्म। लक्षणं किं? शेषं लक्षणमिति कथम्? कर्मणः लक्षणं किम् அப்படின்னாக்கா संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वं कर्मणः लक्षणं। तत्र लक्ष्यं किं? कर्म। शेषं लक्षणं नाम संयोगभिन्नत्वे सति असमवायिकारणत्वं तस्य लक्षणं। तत् लक्षणं नाम असाधारणधर्मः। कस्य असाधारणधर्मः? कर्मणः असाधारणधर्मः। इति तत्र कर्म इत्याकारकं यद्वर्तते तत् संयोगकार्यस्य कृते असमवायिकारणं भवति। संयोगः नाम किं? द्वयोः संयोगः, द्रव्ययोः एव संयोगो भवति। इदम् अयं हस्तः, अयमपि हस्तः, द्वयोः संयोगः, हस्तयोः संयोगः। तत्र एषः अपि हस्तः द्रव्यं, एतदपि एषोपि हस्तः द्रव्यम्। अतः द्रव्ययोः संयोगः। पश्यतु, द्रव्ययोः संयोगः इति चेत् तदानीं यद्द्रव्यं वर्तते तत् समवायिकारणं भवति।
समवायिकारणत्वं द्रव्यस्य लक्षणम् इति उक्तं खलु पूर्वं हस्तयोः संयोगः अतः हस्तः समवायिकारणः संयोगः असमवायिकारणः। हाँ तत्र संयोगः तदानीमेव भवति यदा हस्ते कर्म जायते। हस्ते कर्म न भवति चेत् संयोगो न भवति। अत्रापि हस्तो भवति अत्रापि हस्तो भवति। यावत्पर्यन्तं हस्तयोः मध्ये सुतराम् एकस्मिन् हस्ते वा कर्म भवेत् तदानीमेव संयोगो जायते। अतः कर्म तु एतस्मिन् समवायसम्बन्धेन अस्ति। गुणः कर्म च समवायसम्बन्धेनैव द्रव्ये भवति। द्रव्ये विद्यमानं सत् कर्मणः संयोगस्य कृते कारणं भवति। अतः तद् असमवायिकारणं। किमभूत् इदानीं संयोगरूपकार्यस्य कृते यत् असमवायिकारणं तत् कर्म तदेव दर्शयति। पश्यतु संयोगस्य कृते यत् असमवायिकारणं तत् कर्म। संयोगस्य असमवायिकारणम् इत्युक्तं तत्र संयोगोऽपि एकः गुणः अस्ति। सोऽपि समवायसम्बन्धेनैव वर्तते द्रव्ये। अतः तदपि असमवायिकारणं भवति वा इति चेत् तन्न। अतः संयोगभिन्नत्वे सति इत्युक्तम्। यथा कर्मद्रव्ये समवायसम्बन्धेन भवति तथा संयोगरूपगुणः अपि समवायसम्बन्धेन द्रव्ये भवति। पश्यतु अत्र संयोगः कार्यं स च संयोगः अस्ति हस्तयोः। यत् यस्मिन् हस्ते कर्म जायते तत्रैव संयोगो भवति। संयोगं विना कर्म विना संयोगो न जायते। यस्मिन् हस्ते कर्म जायते तत्र यथा संयोगसम्बन्धेन कर्म वर्तते तथा तत्र संयोगसम्बन्धे समवायसम्बन्धेन कर्म वर्तते तथा तत्रैव समवायसम्बन्धेन संयोगोऽपि अस्ति। यतोहि संयोगः गुणः सः द्विनिष्ठः एतस्मिन्नपि भवेत् एतस्मिन्नपि भवेत् तदानीमेव भवति संयोगः। अतः संयोगः एतस्मिन् हस्ते कर्म जातं तस्मिन् एव हस्ते संयोगोऽपि वर्तते। अतः यथा संयोगरूपकार्यस्य कृते असमवायिकारणं कर्म भवति तथैव संयोगोऽपि भवति। अतः संयोग असमवायिकारणत्वं यथा कर्मणि तथा संयोगेऽपि आयाति। लक्षणं तु कर्मणः संयोगरूपगुणे अतिव्याप्तं भवति। अतः संयोगभिन्नत्वे सति इत्युक्तं। सत्यं संयोगः समवायसम्बन्धेन वर्तते परन्तु संयोगभिन्न समवायसम्बन्धेन विद्यमानं चेत् कर्म। अतः संयोगभिन्नं यत् समवायसम्बन्धेन विद्यमानं कर्म तदेव संयोगरूपकार्यस्य कृते असमवायिकारणं भवति। ज्ञातम्? अतः किञ्चित् ज्ञातं चेत् द्वित्रिवारं बुद्धिं तत्र योजयतु तदानीं ज्ञायते। द्वित्रिवारं पठनीयमपि तदानीम् अवगतं भवति। अवश्यं चेत् श्रोतव्यं तदानीं तद्दर्शयन्ति। विभिन्ने परमाणुद्वये अदृष्टवशात् क्रिया जायते। एकम् उदाहरणमपि दर्शयति। परमाणुद्वये संयोगात् द्व्यणुकं जायते। परमाणुद्वयसंयोगात् द्व्यणुकं जायते। परमाणुद्वयात् यत् उत्पन्नं तत् द्वयोः अणोः समवायः संयोगः जायते। परमाणुद्वयसंयोगात् द्व्यणुकं जायते। द्व्यणुकद्वयसंयोगात् त्रयसंयोगात् त्र्यणुकं जायते। त्र्यणुकचतुष्टयसंयोगात् चतुरणुकं जायते। एवं महा अवयवः सिद्धो भवति। अवयवी सिद्धो भवति। एवं ज्ञायते। अतः परमाणुद्वयसंयोगो भवति चेत् संयोगवशात्
संयोगः यत् परमाणुद्वये यदा परमाणुद्वये संयोगात् द्वणुकं जायते परन्तु परमाणुद्वये संयोगः तदैव भवति यदा परमाणुद्वये क्रिया भवति कर्म भवति कर्म इव क्रिया सा क्रिया मया कदापि न क्रियते अहं तत्र कारणं न तत्र तु अदृष्टवशात् भवति नाम धर्मवशात् अथवा अधर्मवशात् अधर्मकार्यं चेत् अधर्मवशात् भवति धर्मकार्यं चेत् धर्मवशात् भवति तदानीम् अदृष्टवशात् क्रिया जायते तदा द्व्यणुकस्य द्रव्यस्य उत्पत्तिः भवति द्व्यणुकस्य उत्पत्तिः भवति यत् द्व्यणुकस्य द्रव्यस्य कारणीभूतः परमाणुद्वयसंयोगः भवति तादृशसंयोगस्य कृते कारणीभूतः परमाणुद्वयसंयोगोऽपि भवति क्रियायाः कृते संयोगः अपेक्षितः सः संयोगः क्रियया जायते क्रियया समुत्पन्नसंयोगेन द्व्यणुकस्य उत्पत्तिः भवति यत् परमाणुद्वयसंयोगः भवति तस्य असमवायिकारणं सा क्रियैव तस्य समवायिकारणं तु द्रव्यम् असमवायिकारणं तु क्रिया एव यावत्पर्यन्तं क्रिया न भवति तावत्पर्यन्तं परमाणुद्वयसंयोग एव न भवति अतः क्रिया एव तत्र असमवायिकारणं भवति इत्यर्थः अतः क्रियायां कर्मणि तत्र लक्षणस्य कस्य लक्षणस्य क्रिया असमवायिकारणत्वरूपलक्षणस्य संयोग असमवायिकारणत्वरूपलक्षणस्य संयोगरूपकार्यस्य कृते असमवायिकारणत्वं क्रियायां वर्तते नाम कर्मणि वर्तते अतः कर्म संयोग असमवायिकारणम् यावत् खलु यदि केवलं तावदेव उच्यते तदानीं क्रियायामेव अतिव्याप्तिर्भवति अतः तत्र संयोगे एव अतिव्याप्तिर्भवति अतः संयोगभिन्नत्वे सति इत्युक्तं संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वं यस्मिन् कर्म वर्तते तस्मिन्नेव संयोगोऽपि अस्ति अतः संयोगोऽपि असमवायिकारणं स्यात् कारणत्वं तस्मिन्नपि सम्भवति अतः संयोगभिन्नत्वे सति इति तत्र दलं निविष्टम् एतावत् दीर्घं लक्षणं अस्ति तदपेक्षया किञ्चित् लघुलक्षणमिति चेत् यथा संयोगगुणस्य लक्षणमुक्तं गुणत्वजातिमत्वमिति तद्वदत्रापि कर्मत्वजातिमत्वं कर्मसामान्यलक्षणं यद्यत् कर्म तत्र सर्वत्रापि कर्मत्वमस्ति अतः कर्मत्वत्वं कर्मणः लक्षणम् इति तदपि सिद्धं भवति अस्तु उत्क्षेपणम् इति एकं कर्म उत्क्षेपणं नाम किम् ऊर्ध्वं गच्छति उत्क्षेपणं कन्दुकम् अधस्तात् नोदयामः चेत् तदानीम् उपरिष्टात् ऊर्ध्वं गच्छति वयम् एकं किमपि क्षिपामः चेत् ऊर्ध्वं गच्छति उत्क्षेपणम् अपक्षेपणं नाम अधस्तात् क्षिप्तं तदेव गुरुत्वाकर्षणबलेन अधस्तात् समायाति तदानीम् अपक्षेपणं कमलपुष्पं तस्य संकोचे आकुञ्चनं भवति त्यागे विकासो भवति सूर्यास्तमनकाले आकुञ्चितं भवति सूर्योदयकाले विकसितं भवति यत् तदानीम् आकुञ्चनं प्रसारणं चन्द्रोदयः चन्द्राकुञ्चनम् एवं चन्द्रस्य विस्तारः तस्य सैव क्षीणभावः एकरेखारूपेण कलारूपेण अवस्था रब्बर् अस्ति तस्य फोम् वर्तते तस्य आकुञ्चनं त्यागे विकासः नाम आकुञ्चनं प्रसारणम् उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणम् अपरमेकं गमनं पूर्वदेशविभागपूर्वक उत्तरदेशसंयोगः पूर्वदेशविभागपूर्वक उत्तरदेशसंयोगः
पूर्वदेशविभागपूर्वकम् उत्तरदेशसंयोगः पूर्वदेशविभागपूर्वकम् उत्तरदेशसंयोगः अत्र विभागो भवति अत्र संयोगः अत्र विभागो भवति अत्र संयोगः सत्यं खलु पूर्वदेशे विभागो भवति चेदेव उत्तरदेशे संयोगः पूर्वदेशविभागपूर्वक उत्तरदेशसंयोगः पूर्वदेशविभागपूर्वक उत्तरदेशसंयोगः तदेव गमनं वस्तुतः उत्क्षेपणादिषु अपि तदेव अस्ति पूर्वदेशम् अधस्ताद्देशं तद् वियोगः भवति ऊर्ध्वदेशे संयोगो भवति तदानीम् उत्क्षेपणम् ऊर्ध्वदेशविभागपूर्वक अधोदेशसंयोगः तदानीम् अपक्षेपणम् पूर्वदेश संकुचितदेशात् विकसितदेशप्राप्तौ विकासः प्रसारणं विकसितदेशात् संकुचितदेशप्राप्तिः नाम पूर्वदेशविभागपूर्वक अन्तर्देश संयोगः तदानीम् आकुञ्चनं वस्तुतः अत्र सर्वत्र एतत् सर्वमपि गमनमेव परन्तु वस्तुतः एतत् एषः विभागः अन्यून अनतिरिक्तविभागः नास्ति उत्क्षेपणं गमनं न भवति गमनम् अपक्षेपणं न भवति इति वक्तुं न शक्यते परन्तु सर्वं गमनमेव एका क्रिया तथापि अस्माकं बुद्धौ किञ्चित् विशदता भवेत् कर्मविषये अतः विभागः कृतः यथा द्रव्यलक्षणे गुणलक्षणं नायाति गुणलक्षणे कर्मलक्षणं नायाति पृथिवीलक्षणे जललक्षणं नायाति तत्र सर्वत्रापि अन्यून अनतिरिक्तविभागः वर्तते प्रकारः तथा अत्र प्रकारः नास्ति उत्क्षेपणापक्षेपणादिविभागः उत्क्षेपणम् अपक्षेपणं न भवति अपक्षेपणं गमनं न भवति इत्येवं रूपेण न सर्वेष्वपि गमनमेव आयाति तथापि अस्माकं बुद्धौ कर्मणि कश्चन विशदता भवेत् प्रकाशः भवेत् विस्तारः भवेत् अतः अस्मत्कृते अत्र पञ्चधा विभज्य दर्शनं कृतं पञ्चैव इति किम् इतोपि अस्माकं बुद्धिवैशद्यार्थं भ्रमणं रेचनं स्यन्दनम् ऊर्ध्वज्वलनम् इत्यपि अस्ति भ्रमणं रेचनं चैव इत्यपि उच्यते तत्र भ्रमणादिकमपि कर्मादिकं वर्तते भ्रमणं नाम किं वर्तुलरूपेण तदपि गमनमेव रेचनं मुखान्तः अस्ति वमनं क्रियते तदानीं रेचनं भवति श्वासरेचनं भवति भ्रमणं रेचनं कफादीनां रेचनं भवति इत्येवं कृत्वा बहिः निष्कासयामः जलमस्ति ऊर्ध्वदेशात् अधस्तात् प्रवाहः भवति तदानीं स्यन्दनं तत् प्रवहते स्यन्दते भ्रमणं रेचनं स्यन्दनम् ऊर्ध्वज्वलनमेव च ऊर्ध्वज्वलनम् अग्निं ऊर्ध्वं ज्वाला गच्छति ऊर्ध्वज्वलनमपि एका क्रिया पूर्वदेश उत्तरदेश गमनम् अपरमेकमस्ति तिर्यग्गमनम् एवमेवं गमनम् ऊर्ध्वगमनम् अभूत् चेत् तिर्यग्गमनमपि अस्ति खलु प्राणिनां चतुष्पदां तिर्यग्गमनं वर्तते एवं भ्रमणादिकमपि अस्ति कर्म परन्तु सर्वमपि गमनमेव भ्रमणेपि गमनमेव स्यन्दनेपि गमनमेव पूर्वदेशविभागः उत्तरदेशसंयोगः भवत्येव अतः भ्रमणादिकमपि अधिकं कर्मादिकं वर्तते कर्मप्रकारादिकं वर्तते परन्तु तत्सर्वं गमने एव अन्तर्भवति एवञ्च क्षेपणादिकमपि गमने एव अन्तर्भवति तथापि शिष्यबुद्धिवैशद्यार्थम् अत्र पञ्चधा विभज्य प्रकारः दर्शितः अतः अयं विभागः अन्यून अनतिरिक्तविभागः न इत्यर्थः एतत् पश्यतु तत्र संयोगे कर्मत्वजादिवत् भ्रमणादीनामपि गमने अन्तर्भावात् न पञ्चविधत्वविरोधः पञ्चैव इत्युक्तं खलु भ्रमणादिकमपि अस्ति खलु दश इति भवेत् खलु इति चेत्
तेषां गमने एव अन्तर्भावः एवं चेत् उत्क्षेपणादिकमपि गमने एव अन्तर्भवति खलु चेत् तत् बुद्धिवैशद्यार्थं पञ्चधा विभज्य प्रोक्तम् एवं चेत् दशधा विभज्यापि बुद्धिवैशद्यार्थम् उच्यते चेत् क्लेशो नास्ति अतः अधिकविशदता इति कृत्वा प्रकारादिकमधिकमेव भवति चेत् अतः पञ्चैव कर्माणि इति चिन्तयन्तु भ्रमणादिकन्तु गमने अन्तर्भवति यद्यपि अन्योन अनतिरिक्तविभागः एषः न इति तस्य लक्षणपुरस्सरं तस्य प्रकारः दर्शितः अनन्तरं सामान्यं परमपरं सामान्यं द्विविधं प्रोक्तं परमपरं चेति सामान्यं परं सामान्यम् अपरं सामान्यं तर्हि सामान्यं नाम किं सामान्यं नाम समानानां भावः समानेषु विद्यमानः एकः भावः धर्मः मनुष्याः समानाः तेषु विद्यमानः भावः कः मनुष्यत्वं पुस्तकानि समानानि पुस्तकत्वं तत् समानो धर्मः आसनम् एतादृशं यद्यत् पश्यति तत्सर्वमपि आसनमित्येव वदति कथं वदति तेषु सर्वेष्वपि आसनत्वरूपभावः भवता अवगतः भवत्या अवगतः अतः आसनम् आसनम् इत्येवं रूपेणैव प्रयोगः यावत्पर्यन्तं सामान्यस्य ग्रहणं न भवति तावत्पर्यन्तं वस्तुपरिचयः पूर्णरूपेण न भवति अतः समानधर्मग्रहणमस्ति खलु तदेव मुख्यं स च समानधर्मः एव जातिः समानेषु विद्यमानः धर्मः जातिः आसनेषु विद्यमानः आसनत्वं घटेषु विद्यमानः घटत्वं ब्राह्मणेषु विद्यमानः ब्राह्मणत्वं वैश्येषु विद्यमानः वैश्यत्वं स्त्रीषु विद्यमानः स्त्रीत्वं यन्त्रेषु विद्यमानः यन्त्रत्वं तदेव समानो धर्मः सामान्यं नाम जातिः इत्युच्यते समानानां भावः इत्युच्यते तदेव तर्हि एतत् सामान्यं धर्मः तद्वस्तु नष्टं चेत् सोपि नष्टो भवति वा घटः नष्टः तदानीं घटत्वं नष्टं वा पुस्तकं नष्टं तर्हि पुस्तकत्वं नष्टं वा नष्टं चेत् अन्यपुस्तकस्य दर्शने पुस्तकमिति बुद्धिः न भवेत् भवति अतः पुस्तकत्वं न नष्टं भवति पुस्तकं नष्टं भवति अतः इदं समानधर्मः एव वर्तते जातिः नित्या सामान्यं नित्यं तत् सामान्यं एतस्मिन् पुस्तके अपि पुस्तकत्वं तत् पुस्तके अपि पुस्तकत्वं भविष्यति यद् उत्पद्यमानं भविष्यति तस्मिन्नपि विद्यमानं पुस्तकत्वमेव सत्यं खलु अनेकेषु पुस्तकेषु अनुगतरूपेण विद्यमानः धर्मः समानरूपेण अनुगत पुस्तकं सर्वमपि अनुसृत्य विद्यमानः धर्मः पुस्तकत्वम् एषः धर्मः एकः नित्यः पुस्तकत्वं भविष्यति यद् भविष्यति उत्पद्यते तदानीं पुस्तकत्वम् उत्पद्यते न उत्पद्यते पुस्तकत्वं तु नित्यम् एतस्मिन् पुस्तके पुस्तकत्वं तस्मिन् पुस्तके पुस्तकत्वम् अपरं नास्ति अन्यत् नास्ति एतदेव पुस्तकत्वं तत्रापि अतः एव तत्र पुस्तकमिति बुद्धिः अन्यथा तत्र पुस्तकमिति बुद्धिर्न स्यात् अन्यत् किमपि स्यात् भवत्येवमेव अतः पुस्तकत्वम् एकं नित्यम् अनेकेषु अनुगतं ब्राह्मणत्वं नित्यम् एकम् अनेकेषु ब्राह्मणेषु अनुगतरूपेण विद्यमानं समानरूपेण विद्यमानम् आसनत्वं नित्यम् एकम् अनेकेषु अनुगतरूपेण विद्यमानं नित्यमेकमनेकानुगतं सामान्यं नित्यत्वे सति
अनेकानुगतत्वं नित्यत्वे सति एकत्वे सति अनेकानुगतत्वं सामान्यस्य लक्षणं देखो नित्यम् अनेकानुगतं सामान्यं द्रव्य गुण कर्म वृत्ति द्रव्ये गुणे कर्मणि च भवति सामान्य द्रव्ये गुणः भवति द्रव्ये कर्म भवति द्रव्ये गुणे कर्मणि च सामान्यं सामान्यं भवति नाम जातिर्भवति द्रव्यत्वं जातिः गुणत्वं जातिः कर्मत्वं जातिः उत्क्षेपणत्वं जातिः रसत्वं जातिः है ना पृथिवीत्वं जातिः द्रव्यं खलु अप्त्वं जातिः जलत्वं द्रव्ये गुणे कर्मणि च भवति नवसु द्रव्येषु भवति आत्मत्वं जातिः है ना अनेकेषु जीवात्मसु वर्तते मनस्त्वं जातिः न जाति कुतः कुतः कथं जातिः एव अनेकेषु मनस्सु इन्द्रियेषु वर्तते चक्षुस्त्वं जातिः अनेकेषु चक्षुषु विद्यमानः एकः धर्मः यथा अनेकेषु पुस्तकेषु वर्तते तथा अतः नित्यम् एकम् अनेकानुगतम् इदं सामान्यं द्रव्ये गुणे कर्मणि च भवति यथा द्रव्यगुणकर्मवृत्ति एषा जातिः परा जातिः अपरा जातिः इति द्विविधा परमपरञ्चेति परा जातिः व्याप्ता जातिः अपरा जातिः न्यूनदेशवृत्तिः कथं द्रव्यत्वं नवसु द्रव्येषु अस्ति पृथिवीत्वं कुत्र अस्ति केवलं पृथिव्यां वर्तते अतः द्रव्यत्वापेक्षया गुण पृथिवीत्वं न्यूनदेशवृत्तिः नाम अपरा परा अपरा परा नाम ज्येष्ठा व्याप्ता अपरा नाम कनिष्ठा अल्पदेशवृत्तिः अव्याप्ता अधिका व्याप्तिः नास्ति तस्य काश्चन जातयः परापि भवति अपरापि भवति आपेक्षिकं खलु पृथिवीत्वं द्रव्यत्वापेक्षया अपरा जातिः तदेव घटत्वापेक्षया परा जातिः घटत्वं तु घटमात्रे अस्ति पृथिवीत्वं तु घटेपि अस्ति आसनेपि अस्ति कटेपि अस्ति भवत्सुपि अस्ति मयि अपि अस्ति है न अतः पृथिवीत्वं परापि भवति अपरापि भवति आपेक्षिकधर्मः सः अतः वदति द्रव्ये गुणे कर्मणि च विद्यमाना जातिः इत्युक्तं खलु तस्याः जातेः एकं नाम सत्ता इत्युक्तं द्रव्ये गुणे कर्मणि अस्ति सामान्यं सा जातिः सत्ता जातिः सा सत्ता जातिः परा जातिः तस्मात् परा नास्ति अन्या तस्मिन् अपरत्वं न भवत्येव परं सत्ता पश्यतु परं सत्ता अपरं द्रव्यत्वादि यथा उक्तं द्रव्यत्वादिकम् अपरं भवति सत्ता तु परा एव भवति अपरा कदापि न भवति तदेव सामान्यं यत् नित्यम् अनेकपदार्थेषु समवायसम्बन्धेन विद्यमानञ्च नित्यम् एकम् अनेकानुगतम् इत्युक्तम् अनेकेषु केन सम्बन्धेन वर्तते समवायसम्बन्धेन वर्तते नित्यत्वे सति अनेकसमवेतत्वं सामान्यस्य लक्षणम् नित्यत्वे सति एकत्वे सति अनेकसमवेतत्वं कस्य लक्षणं सामान्यस्य लक्षणम् तस्य लक्षणमिदं नित्यत्वे सति अनेकसमवेतत्वं नित्यत्वविशेषणानुपादानि नित्यत्वं नमस्तु अनेकसमवेतत्वम् एकमेव तावदेव भवतु चेत् अनेकसमवेतत्वं संयोगेपि अस्ति संयोगः द्विनिष्ठः एकस्मिन् अस्ति वा नास्ति अनेकेषु वर्तते केन सम्बन्धेन अस्ति समवायसम्बन्धेन वर्तते अतः अनेकसमवेतत्वं मात्रमुच्यते चेत् अस्य लक्षणस्य कस्य लक्षणस्य सामान्यलक्षणस्य संयोगे गुणे अतिव्याप्तिः भवति अतः नित्यत्वे सति इत्युक्तम्
लक्षणं कस्य सामान्यस्य सामान्यस्य अनेकसमवेतत्वमात्रमुच्यते चेत् अनेकसमवेतत्वं यथा सामान्ये अस्ति अनेकेषु अस्ति खलु पुस्तकत्वं सामान्ये अस्ति तथा अनेकसमवेतत्वं संयोगेपि भवति संयोगः कर्म वा सामान्यं वा न अतः गुणे अतिव्याप्तिः अतः किमुक्तं नित्यत्वे सति इत्युक्तं संयोगः नित्यः नास्ति उत्पद्यते द्रव्ययोः संयोगे उत्पत्तिः विभागः नाशः अतः नित्यत्वे सति इत्युक्तं नित्यत्वे सति इति उच्यते चेत् संयोगे अतिव्याप्तिर्न भवति तत्र अनेकसमवेतत्वं वर्तते चेदपि नित्यत्वस्य अभावात् संयोगे अतिव्याप्तिर्न भवति अतः दर्शयतु नित्यत्वविशेषण अनुपादाने अनेकसमवेतत्वस्य संयोगादौ सत्त्वात् अतिव्याप्तिः तद्वारणाय अनेकसमवेतत्वमिति सामान्यजातिः द्रव्यगुणकर्मसु वर्तते सामान्यमित्याकारिका तु इत्याकारकं तु जातिः सा जातिः कुत्र अस्ति द्रव्ये गुणे कर्मणि च वर्तते इति नित्यत्वे सति अनेकसमवेतत्वम् अस्य कस्य लक्षणं सामान्यस्य लक्षणम् इत्यर्थः इति अत्र लक्ष्या का लक्ष्यं किं सामान्यं लक्षणं किं नित्यत्वे सति अनेकसमवेतत्वं नित्यत्वे सति अनेकसमवेतत्वं सामान्यस्य लक्षणम्